శ్రీ దత్తాత్రేయ స్తోత్రం ఆర్థిక ఇబ్బందుల్లో ఉన్నవారు కష్టాలు పోగొట్టుకోవాలనుకుంటున్నవారు ఈ దత్తాత్రేయ స్తోత్రాన్ని నిత్యం పారాయణం చేయడం వల్ల గురు అనుగ్రహంతో మీ కష్టాలను పోగొట్టుకోవచ్చు గురు అనుగ్రహం అంటే మనకి అన్నింట విజయాలే జటాధరం శూలహస్తం కృపానిధిం सर्वरोगहरं देवं दत्तात्रेयामहं भजे जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपादविमुक्ताय दत्तात्रेया नमोऽस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोऽस्तु ते ह्रस्वदीघा नामगोत्राविवर्जिता विवर्जिता पञ्चभूतकदीप्ताय दत्तात्रेय नमोऽस्तु ते यज्ञभोक्त्रे च यज्ञाय यज्ञरूपाधराय एग्णा च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते अदौ ब्रह्मा हरिर्मध्येप्यन्ते देवशदाशिवः मूर्तित्रयास्वरूपाय दत्तात्रेय नमोऽस्तु ते दिगम्बराय दिव्याय दिव्यरूपाधराय च सदोदितपरब्रह्म दत्तात्रेय नमोऽस्तु ते जम्बूद्वीपे महक्षेत्रे मातापुरनिवासिने जय मां वसतां देव दत्तात्रेय नमोऽस्तु ते भिक्षाटनं गृहे ग्रामे पात्रं नाना नानास्वादुमयी भिक्षा दत्तात्रेय नमोऽस्तु ते अवधूत सदानन्द परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय नमोऽस्तु ते सत्यरूपा सदाचार सत्यधर्मपरायण सत्याश्रयपरोक्षाय दत्तात्रेय नमोऽस्तु ते शूलहस्तगदापाणि वनमाला सुखं धरा यज्ञसूत्रधर ब्रह्मन् दत्तात्रेय नमोऽस्तु ते क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरं स्तोत्रं दत्तात्रेया नमोऽस्तु ते दत्तविद्याय लक्ष्मीशा दत्तस्यात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रेया नमोऽस्तु ते ब्रह्मज्ञानमयी मुद्रा वस्त्रमकाशभूतले प्रज्ञानघनबोधाय दत्तात्रेया नमोऽस्तु ते शत्रुनाशकरं स्तोत्रं सर्वपा इदं स्तोत्रं महद्दिव्यं दत्तप्रत्यक्षकारकं प्रसादाश्च नारदेना प्रकीर्तितम् నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి